श्री गोवर्धन धराष्टकम् गोवर्धनधराष्टकं गोपनारीमुखाम्भोजभास्करं वेणुवाद्यकम् राधिकारसभोक्तारं गोवर्धनधरं भजे आभीरनगरी आभीरनगरीप्राणप्रियं सत्यपराक्रमं स्वभृत्यभयभेत्तारं गोवर्धनधरं भजे व्रजस्त्रीविप्रयोगाग्नेनिवारकमहर्निशम् महामरकतश्यामं गोवर्धनधरं भजे नवकञ्जनिभाक्षं च गोपीजनमनोहरं वनमालाधरं शश्वद्गोवर्धनधरं भजे भक्तवाञ्छाकल्पवृक्षं नवनीतपयोमुखम् यशोदामातृसानन्दम् गोवर्धनधरं भजे अनन्यकृतहृद्भावपूरकम् पीतवाससं रासमण्डलमध्यस्थम् गोवर्धनधरं भजे ध्वजवज्रादिसच्चिह्न राजच्छरणपङ्कजम् शृङ्गाररसमर्मज्ञम् गोवर्धनधरं भजे पुरुहूतमहावृष्टिर्नाशकम् गोगणावृतम् भक्तनेत्तचकोरेन्दुम् गोवर्धनधरम् भजे गोवर्धनधराष्टकमिदम् यः प्रपठेत् सुधीः सर्वदानन्यभावेन स कृष्णो रतिमाप्नुयात् रचितम् भक्तिलाभाय धारकानाम् सनातनम् मुक्तिदं सर्वजन्तूनां गोवर्धनधराष्टकम् इति गोवर्धनधराष्टकम्